श्री विष्णु सहस्रनाम स्तोत्रम। ओम सकल सौभाग्यदायक श्री विष्णु सहस्रनाम स्तोत्रम। हरि ओम। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। किमेकं दैवकं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात्। जगतप्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च। विश्वरूपमहादेव देवदेव जगत्पते त्वमेव प्रत्यक्षं तत्त्वं त्वमेव परमं तपः। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपरुषः साक्षी क्षेत्रज्ञो अक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वशर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः। अग्राह्यः शाश्वतो कृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदप्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। अग्राह्यः शाश्वतो कृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरः विकुरः स्वामी लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताध्यक्षः सत्यान्तः परोधिकः। सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपिरमे आत्मा सर्वयोगविनिसृतः वसुर्वसुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः महर्षिः कपीन्द्रो भूतो महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनेसः कर्मस्वामी सर्वलोकमहेश्वरः सुशीलः सुभ्रुजो धर्मः सूक्ष्मः सूक्ष्मतरः सती। अग्रश्रियः प्रभुर्वीरः शौरिर्जनकः प्रभुः श्रीधरः श्रीनिवासश्च श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीपतिः श्रीमान् श्रीविभावनः श्रीविभूषणः श्रीविभूष्यः श्रीनिवासः श्रीधरः। विजयः जयन्तश्च विजयः सत्यसञ्जयः सत्यधर्मः पराक्रमः। महर्षिः कपीन्द्रो भूतो महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्यवपुः श्रीमान् अमेयात्मा महीधृगः महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिदमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विश्वरूपो महास्वनः अनन्तो हुतभुग्भोक्ता सुखदोऽनेकजोऽग्रजः अनिर्वीण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्यूरुजितशास्नी अनिर्देश्यवपुः श्रीमान् अमेयात्मा महीधृगः महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिः दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विश्वरूपो महास्वनः
अनन्तो हुतभुग्भोक्ता सुखदोऽनेकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदस्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्यूरुजितः शास्मी शक्तिधरः सर्वदर्शी विजयः जेत्यनन्तजित् अनन्तो महदङ्कोभ्यः सत्त्ववान् सत्त्वमूर्तिमान् अनन्तश्रीः जितस्थाणुः ऋषयो भूषणो भवः अनर्थो अर्थो महाकोशो महाभोगो महाधनः ओज्झोजितोऽभिनिज्जो अनिर्विण्णस्थविष्ठः भूः तरस्वी यत्प्रातिलोमश्च प्रसादात्मा प्रसन्नगः प्रत्ययः प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युज्जरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञः यज्ञपतिः यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुग् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनः सृष्टा क्षितीशः पापनाशनः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीवत्सवक्षः श्रीकण्ठः श्रीधराः श्रीनिवासः श्रीपतिः श्रीमतां श्रेष्ठः श्रीवत्सभृत् श्रीविभावनः श्रीधरः श्रीनिधिः श्रीमान् श्रीविभूषणभूषणः श्रीप्रिय श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गस्यतानन्दः जन्दिस्ज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिह्न संशयः उदीर्णः सर्वतश्चक्षुर्निरञ्जनः समङ्गयः विजयो जय सत्यसन्धर्माध्यक्षकृताक्षरः चतुरात्मा चतुर्भावश्चतुर्व्यूहश्चतुर्गतिः एकपद्विपत्त्रिपच्चतुष्पाद्बहुपद्गतिः सुप्रसन्नो वसुर्वसुः नायकोनैकचेतनः अग्रणीयश्रयणीयश्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दुश्जन्दिस्ज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिह्न संशयः उदीर्णः सर्वतश्चक्षुर्निरञ्जनः समङ्गयः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महामूर्तिर्महाद्युतिः अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकः नैकः सवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृताहिरचलोचलः सुप्रसन्नो वसुप्राणो वसुदेवो वसुप्रदः वसुप्रदो वसुप्राणो वसुदेवः वसुप्रदः वसुप्रदो वसुप्राणो वसुदेवः वसुप्रदः सद्गतिः सत्कृतिः साधुः जह्नुर्नारायणो नरः असङ्ख्येयो अप्रमेयात्मा विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर् अमोघः शुचिरुर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वेद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहः गुरुः गुरुतमो धाम सत्यासत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणीर्श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्निः अनिलो धरणिधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः असङ्ख्येयो अप्रमेयात्मा विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर् अमोघः शुचिरुर्जितः
अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहः गुरुः गुरुतमो धाम सत्यासत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणीर्श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्तको वह्निः अनिलो धरणिधरः सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः असंख्ययो अप्रमेयात्मा विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर् अमोघः शुचिरुर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् अमेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहः गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणीर्गामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धविश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्तको वह्निर् अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरुर्जितः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यवपुः श्रीमान् अमेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्वरूपो महास्वनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनात्सनातनतमः कपिलः कपिरव्ययः स्वस्तिदस्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रस्कुण्डलीचक्री विक्रम्यूर्जितशासनी शक्तिधरः सर्वदर्शी विजयश्जेत्यनन्तजित् अनन्तो महद्धङ्कोभ्यः सत्त्ववान् सत्त्वमूर्तिमान् अनन्तश्रीर्जितस्थाणुः भूषयोभूषणो भवः अनर्थोऽर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूः भुवस्वरः
तरस्वी प्रातिलोमश्च प्रसादात्मा प्रसन्नगः प्रत्ययः प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवस्वस्तरुः तारः सविता प्रपितामहः यज्ञः यज्ञपतिः यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनिस्वयं जातो वैखानः सामगायनः देवकीनन्दनश्रेष्ठ क्षितीशः पापनाशनः शङ्खबृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीवत्सवक्षः श्रीकण्ठः श्रीधरा श्रीनिवासः श्रीपतिः श्रीमतां श्रेष्ठः श्रीवत्सभृत्श्रीविभावनः श्रीधर श्रीनिधिः श्रीमान् श्रीविभूषणभूषणः श्रीप्रियः श्रीकरश्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वाङ्गः शतानन्दः नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः उदीर्णः सर्वतश्चक्षुः निरञ्जनः समङ्गयः विजयो जयसत्यसन्धो धर्माध्यक्षः कृताक्षरः चतुरात्मा चतुर्भावः चतुर्व्यूहश्चतुर्गतिः एकपद्विपदत्रिपदः चतुष्पाद्बहुपद्गतिः सुप्रसन्नो वसुवासुः नायकोऽनेकचेतनः अग्रण्यश्रेयनश्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वाङ्गः शतानन्दः नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः उदीर्णः सर्वतश्चक्षुः निरञ्जनः समङ्गयः विजयो जयकत्यसन्धो धर्माध्यक्षः कृताक्षरः चतुरात्मा चतुर्भावः चतुर्व्यूहश्चतुर्गतिः एकपद्विपदत्रिपदः चतुष्पाद्बहुपद्गतिः सुप्रसन्नो वसुवासुः नायकोऽनैकचेतनः अग्रण्यश्रेयनश्रेयः श्रीमान् लोकत्रयाश्रयः विश्वेशः विश्वनाथः विश्वरूपः विश्वात्मा च सर्वात्मा सर्वेश्वरः सर्वज्ञः सर्वभूताधिपः अनन्तशक्तिः अनन्तात्मा अनन्तज्ञानसम्पन्नः अनन्तधनधर्मः अनन्तसौभाग्यसम्पन्नः अनन्तबलशक्तिः अनन्तस्मितम् अनन्तहासः अनन्तवाणी अनन्तप्रभु अनन्तसद्गुरुः अनन्तपद्मनाभः अनन्तविष्णुः अनन्तपुरुषः अनन्तचक्रधरः अनन्तगदाधरः अनन्तसन्धिः अनन्तप्रियः अनन्तवेद्यः अनन्तसर्वदर्शी अनन्तसर्वशक्तिमान् अनन्तसर्वभूतनाथः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय महाभागो व्यास उवाच अथ श्रीविष्णुसहस्रनामस्तोत्रं श्रुत्वा सः सर्वसिद्धिं प्राप्नोति सर्वपापैः प्रमुच्यते आयुः धनम् आरोग्यं सौभाग्यं च लभते ईश्वरः उवाच अथ यः विष्णुसहस्रनामस्तोत्रं पठेत् सः सर्वसिद्धिं प्राप्नोति सर्वपापैः प्रमुच्यते आयुः धनं सौभाग्यं आरोग्यं च लभते यः पठति श्रद्धया सः चिरञ्जीवी भवति ब्रह्मोवाच अथ लः श्रीविष्णुसहस्रनामस्तोत्रं पठति सः पापमुक्तः भवति सर्वसिद्धिं प्राप्नोति आयुष्यं धनम् आरोग्यं सौभाग्यं च लभते पार्वत्य उवाच हे महादेव कृपया मम विष्णुसहस्रनामस्तोत्रस्य महत्त्वं कथयतु किं पाठेन का सिद्धयः प्राप्ताः भवन्ति कथं लाभः साध्यते श्रीभगवान् उवाच हे पार्वती यः भक्तः श्रद्धया विष्णुसहस्रनामस्तोत्रं पठति स सर्वपापैः प्रमुच्यते सर्वसिद्धिं प्राप्नोति लम्बायुः धनम् आरोग्यं सौभाग्यं च लभते भक्तजनः मोक्षमार्गं प्राप्नुवन्ति
मम अनुकंपा तेषां सहैव भवति। श्री गुरुर्ब्रह्मा श्री गुरुर्विष्णुः श्री गुरुर्देवो महेश्वरः श्री गुरुरात्मा सदाशिवो श्री गुरुर्वेदांत कारणम्। अस्य श्री विष्णुसहस्रनामस्तोत्रमन्त्रस्य सर्वसिद्धिर्भवतु मे भव। शुभं करोति कल्याणम् आयुष्यम् आरोग्यं धनसम्पदः। श्री विष्णुसहस्रनाम स्तोत्रम संपूर्णम्। ओम नमो भगवते वासुदेवाय नमः।